श्रीगङ्गाष्टोत्तरशतनामस्तोत्रम्। गङ्गा त्रिपथगा देवी शम्भुमौलिविहारिणी जाह्नवी पापहन्त्री च महापातकनाशिनी पतितोद्धारिणी स्रोत स्वती परमवेगिनी विष्णुपादाब्जसम्भूता विष्णुदेहकृतालया स्वर्गाब्धिनिलया साध्वी स्वर्णदीसुरनिम्नगा मन्दाकिनी महावेगा स्वर्णशृङ्गप्रभेदिनी देवपूज्यतमा दिव्या दिव्यस्थाननिवासिनी सुचारुनीररुचिरा महापर्वतभेदिनी भागीरथी भगवती महामोक्षप्रदायिनी सिन्धुसङ्गगता शुद्धा रसातलनिवासिनी महाभोगा भोगवती सुभगानन्ददायिनी महापापहरा पुण्या परमाह्लाददायिनी पार्वती शिवपत्नी च शिवशीर्षगतालया शम्भोर्जटामध्यगता निर्मला निर्मलानना महाकलुषहन्त्री च जह्नुपुत्री जगत्प्रिया त्रैलोक्यपावनी पूर्णा पूर्णब्रह्मस्वरूपिणी जगत्पूज्यतमा चारु रूपिणी जगदम्बिका लोकानुग्रहकर्त्री च सर्वलोकदयापरा याम्यभीतिहरा तारा पारा संसारतारिणी ब्रह्माण्डभेदिनी ब्रह्म कमण्डलुकृतालया सौभाग्यदायिनी पुंसां निर्वाणपददायिनी अचिन्त्यचरिता चारु रुचिरातिमनोहरा मर्त्यस्था मृत्युभयहा स्वर्गमोक्षप्रदायिनी पापापहारिणी दूर चारिणी वीचिधारिणी कारुण्यपूर्णा करुणा मयी दुरितनाशिनी गिरिराजसुता गौरी भगिनी गिरिशप्रिया मेनका गर्भसम्भूता मैनाक भगिनी प्रिया आद्या त्रिलोकजननी त्रैलोक्यपरिपालिनी तीर्थश्रेष्ठतमा श्रेष्ठा सर्वतीर्थमयी शुभा चतुर्वेदमयी सर्वा पितृसन्तृप्तिदायिनी शिवदा शिवसायुज्य दायिनी शिववल्लभा तेजस्विनी त्रिनयना त्रिलोचनमनोरमा सप्तधारा शतमुखी सगरान्वयतारिणी मुनिसेव्या मुनिसुता जह्नुजानुप्रभेदिनी मकरस्था सर्वगता सर्वाशुभनिवारिणी सुदृश्या चाक्षुषी तृप्ति दायिनी मकरालया सदानन्दमयी नित्या नन्ददानगपूजिता सर्वदेवाधिदेवैश्च परिपूज्य पदाम्बुजा एतानि मुनिशार्दूल नामानि कथितानि ते शस्तानि जाह्नवी देव्याः सर्वपापहराणि च। य इदं पठते भक्त्या। प्रातरुत्थाय नारद। गङ्गायाः परमं पुण्यं नामाष्टशतमेव हि। तस्य पापानि नश्यन्ति ब्रह्महत्यादिकान्यपि। आरोग्यमतुलं सौख्यं लभते नात्र संशयः। यत्र कुत्रापि संस्नायात् पठेत् स्तोत्रमनुत्तमं। तत्रैव गङ्गास्नानस्य फलं प्राप्नोति निश्चितम्। प्रत्यहं प्रपठेदेतद् गङ्गानामशताष्टकम्। सोऽन्ते गङ्गामनुप्राप्य प्रयाति परमं पदम्। गङ्गायां स्नानसमये यः पठेद्भक्तिसंयुतः सोऽश्वमेधसहस्राणां फलमाप्नोति मानवः। गवामयुतदानस्य यत्फलं समुदीरितं तत्फलं समवाप्नोति पञ्चम्यां प्रपठेन्नरः। कार्तिक्यां पौर्णमास्यां तु स्नात्वा सागरसङ्गमे यः पठेत् स महेशत्वं याति सत्यं न संशयः। गङ्गा त्रिपथगा देवी शम्भुमौलिविहारिणी जाह्नवी पापहन्त्री च महापातकनाशिनी। पतितोद्धारिणी स्रोत स्वती परमवेगिनी। विष्णुपादाब्जसम्भूता विष्णुदेहकृतालया। स्वर्गाब्धिनिलया साध्वी स्वर्णदीसुरनिम्नगा। मन्दाकिनी महावेगा स्वर्णशृङ्गप्रभेदिनी। देवपूज्यतमा दिव्या दिव्यस्थाननिवासिनी। सुचारुनीररुचिरा महापर्वतभेदिनी। भागीरथी भगवती महामोक्षप्रदायिनी। सिन्धुसङ्गगता शुद्धा रसातलनिवासिनी। महाभोगा भोगवती सुभगानन्ददायिनी। महापापहरा पुण्या परमाह्लाददायिनी। पार्वती शिवपत्नी च शिवशीर्षगतालया। शम्भोर्जटा मध्यगता निर्मला निर्मलानना। महाकलुषहन्त्री च जह्नुपुत्री जगत्प्रिया। त्रैलोक्यपावनी पूर्णा पूर्णब्रह्मस्वरूपिणी। जगत्पूज्यतमा चारु रूपिणी जगदम्बिका। लोकानुग्रहकर्त्री च सर्वलोकदयापरा। याम्यभीतिहरा तारा पारा संसारतारिणी। ब्रह्माण्डभेदिनी ब्रह्म कमण्डलुकृतालया। सौभाग्यदायिनी पुंसां निर्वाणपददायिनी। अचिन्त्यचरिता चारु रुचिरातिमनोहरा। मर्त्यस्था मृत्युभयहा स्वर्गमोक्षप्रदायिनी। पापापहारिणी दूर चारिणी वीचिधारिणी। कारुण्यपूर्णा करुणा मयि दुरितनाशिनी। गिरिराजसुता गौरी भगिनी गिरिशप्रिया। मेनका गर्भसम्भूता मैनाक भगिनी प्रिया। आद्या त्रिलोकजननी त्रैलोक्यपरिपालिनी। तीर्थश्रेष्ठतमा श्रेष्ठा सर्वतीर्थमयी शुभा। चतुर्वेदमयी सर्वा पितृसन्तृप्तिदायिनी। शिवदा शिवसायुज्य दायिनी शिववल्लभा। तेजस्विनी त्रिनयना त्रिलोचनमनोरमा। सप्तधारा शतमुखी सगरान्वयतारिणी। मुनिसेव्या मुनिसुता जह्नुजानुप्रभेदिनी। मकरस्था सर्वगता सर्वाशुभनिवारिणी। सुदृश्या चाक्षुषी तृप्ति दायिनी मकरालया। सदानन्दमयी नित्या नन्ददा नगपूजिता। सर्वदेवाधिदेवैश्च परिपूज्य पदाम्बुजा। एतानि मुनिशार्दूल नामानि कथितानि ते। शस्तानि जाह्नवी देव्याः सर्वपापहराणि च। य इदं पठते भक्त्या प्रातरुत्थाय नारद। गङ्गायाः परमं पुण्यं नामाष्टशतमेव हि। तस्य पापानि नश्यन्ति ब्रह्महत्यादिकान्यपि। आरोग्यमतुलं सौख्यं लभते नात्र संशयः। यत्र कुत्रापि संस्नायात् पठेत् स्तोत्रमनुत्तमं। तत्रैव गङ्गास्नानस्य फलं प्राप्नोति निश्चितम्। प्रत्यहं प्रपठेदेतद् गङ्गानामशताष्टकम्। सोऽन्ते गङ्गामनुप्राप्य प्रयाति परमं पदम्। गङ्गायां स्नानसमये यः पठेद्भक्तिसंयुतः। सोऽश्वमेधसहस्राणां फलमाप्नोति मानवः। गवामयुतदानस्य यत्फलं समुदीरितं। तत्फलं समवाप्नोति पञ्चम्यां प्रपठेन्नरः। कार्तिक्यां पौर्णमास्यां तु स्नात्वा सागरसङ्गमे। यः पठेत् स महेशत्वं याति सत्यं न संशयः। गङ्गा त्रिपथगा देवी शम्भुमौलिविहारिणी। जाह्नवी पापहन्त्री च महापातकनाशिनी। पतितोद्धारिणी स्रोत स्वती परमवेगिनी। विष्णुपादाब्जसम्भूता विष्णुदेहकृतालया। स्वर्गाब्धिनिलया साध्वी स्वर्णदीसुरनिम्नगा। मन्दाकिनी महावेगा स्वर्णशृङ्गप्रभेदिनी। देवपूज्यतमा दिव्या दिव्यस्थाननिवासिनी। सुचारुनीररुचिरा महापर्वतभेदिनी। भागीरथी भगवती महामोक्षप्रदायिनी। सिन्धुसङ्गगता शुद्धा रसातलनिवासिनी। महाभोगा भोगवती सुभगानन्ददायिनी। महापापहरा पुण्या परमाह्लाददायिनी। पार्वती शिवपत्नी च शिवशीर्षगतालया। शम्भोर्जटामध्यगता निर्मला निर्मलानना। महाकलुषहन्त्री च जह्नुपुत्री जगत्प्रिया। त्रैलोक्यपावनी पूर्णा पूर्णब्रह्मस्वरूपिणी। जगत्पूज्यतमा चारु रूपिणी जगदम्बिका। लोकानुग्रहकर्त्री च सर्वलोकदयापरा। याम्यभीतिहरा तारा पारा संसारतारिणी। ब्रह्माण्डभेदिनी ब्रह्म कमण्डलुकृतालया। सौभाग्यदायिनी पुंसां निर्वाणपददायिनी। अचिन्त्यचरिता चारु रुचिरातिमनोहरा। मर्त्यस्था मृत्युभयहा स्वर्गमोक्षप्रदायिनी। पापापहारिणी दूर चारिणी वीचिधारिणी। कारुण्यपूर्णा करुणा मयि दुरितनाशिनी। गिरिराजसुता गौरी भगिनी गिरिशप्रिया। मेनका गर्भसम्भूता मैनाक भगिनी प्रिया। आद्या त्रिलोकजननी त्रैलोक्यपरिपालिनी। तीर्थश्रेष्ठतमा श्रेष्ठा सर्वतीर्थमयी शुभा। चतुर्वेदमयी सर्वा पितृसन्तृप्तिदायिनी। शिवदा शिवसायुज्य दायिनी शिववल्लभा। तेजस्विनी त्रिनयना त्रिलोचनमनोरमा। सप्तधारा शतमुखी सगरान्वयतारिणी। मुनिसेव्या मुनिसुता जह्नुजानुप्रभेदिनी। मकरस्था सर्वगता सर्वाशुभनिवारिणी। सुदृश्या चाक्षुषी तृप्ति दायिनी मकरालया। सदानन्दमयी नित्या नन्ददानगपूजिता। सर्वदेवाधिदेवैश्च परिपूज्य पदाम्बुजा। एतानि मुनिशार्दूल नामानि कथितानि ते। शस्तानि जाह्नवी देव्याः सर्वपापहराणि च। य इदं पठते भक्त्या प्रातरुत्थाय नारद। गङ्गायाः परमं पुण्यं नामाष्टशतमेव हि। तस्य पापानि नश्यन्ति ब्रह्महत्यादिकान्यपि। आरोग्यमतुलं सौख्यं लभते नात्र संशयः। यत्र कुत्रापि संस्नायात् पठेत् स्तोत्रमनुत्तमं। तत्रैव गङ्गास्नानस्य फलं प्राप्नोति निश्चितम्। प्रत्यहं प्रपठेदेतद् गङ्गानामशताष्टकम्। सोऽन्ते गङ्गामनुप्राप्य प्रयाति परमं पदम्। गङ्गायां स्नानसमये यः पठेद्भक्तिसंयुतः। सोऽश्वमेधसहस्राणां फलमाप्नोति मानवः। गवामयुतदानस्य यत्फलं समुदीरितं। तत्फलं समवाप्नोति पञ्चम्यां प्रपठेन्नरः। कार्तिक्यां पौर्णमास्यां तु स्नात्वा सागरसङ्गमे। यः पठेत् स महेशत्वं याति सत्यं न संशयः। गङ्गा त्रिपथगा देवी शम्भुमौलिविहारिणी। जाह्नवी पापहन्त्री च महापातकनाशिनी। पतितोद्धारिणी स्रोत स्वती परमवेगिनी। विष्णुपादाब्जसम्भूता विष्णुदेहकृतालया। स्वर्गाब्धिनिलया साध्वी स्वर्णदीसुरनिम्नगा। मन्दाकिनी महावेगा स्वर्णशृङ्गप्रभेदिनी। देवपूज्यतमा दिव्या दिव्यस्थाननिवासिनी। सुचारुनीररुचिरा महापर्वतभेदिनी। भागीरथी भगवती महामोक्षप्रदायिनी। सिन्धुसङ्गगता शुद्धा रसातलनिवासिनी। महाभोगा भोगवती सुभगानन्ददायिनी। महापापहरा पुण्या परमाह्लाददायिनी। पार्वती शिवपत्नी च शिवशीर्षगतालया। शम्भोर्जटामध्यगता निर्मला निर्मलानना। महाकलुषहन्त्री च जह्नुपुत्री जगत्प्रिया। त्रैलोक्यपावनी पूर्णा पूर्णब्रह्मस्वरूपिणी। जगत्पूज्यतमा चारु रूपिणी जगदम्बिका। लोकानुग्रहकर्त्री च सर्वलोकदयापरा। याम्यभीतिहरा तारा पारा संसारतारिणी। ब्रह्माण्डभेदिनी ब्रह्म कमण्डलुकृतालया। सौभाग्यदायिनी पुंसां निर्वाणपददायिनी। अचिन्त्यचरिता चारु रुचिरातिमनोहरा। मर्त्यस्था मृत्युभयहा स्वर्गमोक्षप्रदायिनी। पापापहारिणी दूर चारिणी वीचिधारिणी। कारुण्यपूर्णा करुणा मयी दुरितनाशिनी। गिरिराजसुता गौरी भगिनी गिरिशप्रिया। मेनका गर्भसम्भूता मैनाकभगिनी प्रिया। आद्या त्रिलोकजननी त्रैलोक्यपरिपालिनी। तीर्थश्रेष्ठतमा श्रेष्ठा सर्वतीर्थमयी शुभा। चतुर्वेदमयी सर्वा पितृसन्तृप्तिदायिनी। शिवदा शिवसायुज्य दायिनी शिववल्लभा। तेजस्विनी त्रिनयना त्रिलोचनमनोरमा। सप्तधारा शतमुखी सगरान्वयतारिणी। मुनिसेव्या मुनिसुता जह्नुजानुप्रभेदिनी। मकरस्था सर्वगता सर्वाशुभनिवारिणी। सुदृश्या चाक्षुषी तृप्ति दायिनी मकरालया। सदानन्दमयी नित्या नन्ददा नगपूजिता। सर्वदेवाधिदेवैश्च परिपूज्य पदाम्बुजा। एतानि मुनिशार्दूल नामानि कथितानि ते। शस्तानि जाह्नवी देव्याः सर्वपापहराणि च। य इदं पठते भक्त्या प्रातरुत्थाय नारद। गङ्गायाः परमं पुण्यं नामाष्टशतमेव हि। तस्य पापानि नश्यन्ति ब्रह्महत्यादिकान्यपि। आरोग्यमतुलं सौख्यं लभते नात्र संशयः। यत्र कुत्रापि संस्नायात् पठेत् स्तोत्रमनुत्तमम्। तत्रैव गङ्गास्नानस्य फलं प्राप्नोति निश्चितम्। प्रत्यहं प्रपठेदेतद् गङ्गानामशताष्टकम्। सोऽन्ते गङ्गामनुप्राप्य प्रयाति परमं पदम्। गङ्गायां स्नानसमये यः पठेद्भक्तिसंयुतः सोऽश्वमेधसहस्राणां फलमाप्नोति मानवः। गवामयुतदानस्य यत्फलं समुदीरितं तत्फलं समवाप्नोति पञ्चम्यां प्रपठेन्नरः। कार्तिक्यां पौर्णमास्यां तु स्नात्वा सागरसङ्गमे यः पठेत् स महेशत्वं याति सत्यं न संशयः। गङ्गा त्रिपथगा देवी शम्भुमौलिविहारिणी जाह्नवी पापहन्त्री च महापातकनाशिनी। पतितोद्धारिणी स्रोत स्वती परमवेगिनी विष्णुपादाब्जसम्भूता विष्णुदेहकृतालया। स्वर्गाब्धिनिलया साध्वी स्वर्णदीसुरनिम्नगा मन्दाकिनी महावेगा स्वर्णशृङ्गप्रभेदिनी। देवपूज्यतमा दिव्या दिव्यस्थाननिवासिनी सुचारुनीररुचिरा महापर्वतभेदिनी। भागीरथी भगवती महामोक्षप्रदायिनी सिन्धुसङ्गगता शुद्धा रसातलनिवासिनी। महाभोगा भोगवती सुभगानन्ददायिनी महापापहरा पुण्या परमाह्लाददायिनी। पार्वती शिवपत्नी च शिवशीर्षगतालया शम्भोर्जटामध्यगता निर्मला निर्मलानना। महाकलुषहन्त्री च जह्नुपुत्री जगत्प्रिया त्रैलोक्यपावनी पूर्णा पूर्णब्रह्मस्वरूपिणी। जगत्पूज्यतमा चारु रूपिणी जगदम्बिका लोकानुग्रहकर्त्री च सर्वलोकदयापरा। याम्यभीतिहरा तारा पारा संसारतारिणी। ब्रह्माण्डभेदिनी ब्रह्म कमण्डलुकृतालया सौभाग्यदायिनी पुंसां निर्वाणपददायिनी। अचिन्त्यचरिता चारु रुचिरातिमनोहरा मर्त्यस्था मृत्युभयहा स्वर्गमोक्षप्रदायिनी। पापापहारिणी दूर चारिणी वीचिधारिणी कारुण्यपूर्णा करुणा मयि दुरितनाशिनी। गिरिराजसुता गौरी भगिनी गिरिशप्रिया मेनका गर्भसम्भूता मैनाक भगिनी प्रिया। आद्या त्रिलोकजननी त्रैलोक्यपरिपालिनी तीर्थश्रेष्ठतमा श्रेष्ठा सर्वतीर्थमयी शुभा। चतुर्वेदमयी सर्वा पितृसन्तृप्तिदायिनी। शिवदा शिवसायुज्य दायिनी शिववल्लभा। तेजस्विनी त्रिनयना त्रिलोचनमनोरमा। सप्तधारा शतमुखी सगरान्वयतारिणी। मुनिसेव्या मुनिसुता जह्नुजानुप्रभेदिनी। मकरस्था सर्वगता सर्वाशुभनिवारिणी। सुदृश्या चाक्षुषी तृप्ति दायिनी मकरालया। सदानन्दमयी नित्या नन्ददा नगपूजिता। सर्वदेवाधिदेवैश्च परिपूज्य पदाम्बुजा। एतानि मुनिशार्दूल नामानि कथितानि ते। शस्तानि जाह्नवी देव्याः सर्वपापहराणि च। य इदं पठते भक्त्या प्रातरुत्थाय नारद। गङ्गायाः परमं पुण्यं नामाष्टशतमेव हि। तस्य पापानि नश्यन्ति ब्रह्महत्यादिकान्यपि। आरोग्यमतुलं सौख्यं लभते नात्र संशयः। यत्र कुत्रापि संस्नायात् पठेत् स्तोत्रमनुत्तमम्। तत्रैव गङ्गास्नानस्य फलं प्राप्नोति निश्चितम्। प्रत्यहं प्रपठेदेतद् गङ्गानामशताष्टकम्। सोऽन्ते गङ्गामनुप्राप्य प्रयाति परमं पदम्। गङ्गायां स्नानसमये यः पठेद्भक्तिसंयुतः। सोऽश्वमेधसहस्राणां फलमाप्नोति मानवः। गवामयुतदानस्य यत्फलं समुदीरितं। तत्फलं समवाप्नोति पञ्चम्यां प्रपठेन्नरः। कार्तिक्यां पौर्णमास्यां तु स्नात्वा सागरसङ्गमे। यः पठेत् स महेशत्वं याति सत्यं न संशयः। इति श्रीमद्भागवत महापुराणे श्रीगङ्गाष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।